ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यवणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवृत्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते स्तन्प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे आदौ तावत् अध्यनगमान् सनि इति सूत्रस्य तत्र गम इत्येतस्य झलादौ सनि परतः दीर्घः भवति इति उदाहरणं जिगांस्यते इति यद् विगतपाठे आरब्धमासीत् तस्य सर्वाणि अपि रूपाणि उक्तानि। ततः इक्समरणे इत्यस्यापि अधिजिगांस्यते इति इण्वद्भावं पुरस्कृत्य रूपाणि उक्तानि। ततः अजादेशस्य इत्युक्तेः गच्छतेः तु अयं दीर्घः न भवति, अतः तत्र तु जिगंस्यते इति भवति। आत्मनेपदत्वेन सञ्जिगंसते इति भवति। किञ्च उपसर्गः यदि नास्ति तर्हि तु जिगंसति इति भवति। ततः इङश्च इति इङ् अध्ययने इति धातोः विषये कश्चन विशेषः पठितः। सूत्रस्य अर्थः उक्तः इङो गमिः स्यात् सनि इति अधिजिगांसते इति उदाहरणं साधितम्। ततः रलो व्युपधात् फलादेः संश्च इति सूत्रम् अस्माभिः पठितुम् आरब्धम्। अस्य सूत्रस्य अर्थः दृष्टः। उश्च इश्च वि ते उपधे यस्य, अत्र नपुंसकलिङ्गत्वेन निर्देशः कृतः अस्ति, अतः ते इत्युक्तं। ते उपधे यस्य अथवा स्त्रीलिङ्गत्वेन निर्देशः अस्ति वा इति वि इति द्विवचने वि उपधे यस्य। अयं विषयः गतपाठे मया नोक्तः, परन्तु अस्ति तु द्विवचनमेव। ते उपधे यस्य नाम द्विवचनम् अत्र तच्छब्दस्य ते उपधे इति उपधे इति स्त्रीलिङ्गे तु अस्ति एव, परन्तु अत्र स्त्रीलिङ्गे अयं प्रयोगः इति चिन्तयामि। उपधा इति एतद् गतं स्त्रीलिङ्गं पुरस्कृत्यैव ते उपधे इति उच्यमानम् अस्ति अत्र। यतोहि उ अपि च इ इत्येव उपधः खलु, अधः अन्त्यात् पूर्व उपधः, अतः अस्तु। यस्य तस्माद्धलादेः रलन्तात् परोक्त्वा सनौ सेटौ वा कितौ स्तः इति तत्र सूत्रस्य अर्थः अस्माभिः दृष्टः। जितिस्वाप्य सम्प्रसारणमिति पूर्वं सम्प्रसारणव्यवस्था या पठिता सापि अत्र स्मारिता द्युत् धातोः सन्दर्भे। ततश्च तत्र सनः कितः पक्षे दिद्युतिषते इति लघुपदगुणाभावयुक्तं रूपं दृष्टं। सनः कित्वा भावपक्षे लघुपदगुणयुक्तं रूपं दिद्यो तिषते इति दृष्टम्। अस्य अन्येषु अपि लकारेषु रूपाणि अस्माभिः उक्तान्येव। ततः तत्र उदुपधत्वस्य उदाहरणान्तरं रुरुचिषते इति दृष्टं। रुचधातुः हलादिः उदुपधः रलन्तश्च, अतः अत्र तदेव कित्तः पक्षे नाम सनः कित्वपक्षे लघुपदगुणः न जातः, कित्वपक्षे तु लघुपदगुणः जातः, रुरोचिषते इति इत्यादीनि रूपाणि तत्र भवन्ति इत्युक्तम्। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्।
वा किताबिति नोपधात्थमान्ताद्वा इत्यतः संयोगाल् लिट् इत्यतश्च तदनुवृत्तेरिति भावः। दिद्युतिषते इति द्युतद्दीप्तौ अनुदात्ते सनिद्वित्वे कित्वात् द्विजाभ्यो सम्प्रसारणम् इत्यभ्यासस्य सम्प्रसारणे पूर्वरूपे सनः कित्वात् लघुपदगुण इति भावः। सनः कित्वा भावे आह द्विद्योतिषते इति पूर्ववत् सनः इत्यात्मनेपदम् इति एतावत्पर्यन्तश्च भागः व्याख्यायाः गते पाठे पठितः। आहत्य एतावान् विशेषः गते पाठे प्रवृत्तः अयम् अस्मत्क्रमे सन्प्रकरणस्य षष्ठः पाठः प्रवृत्तोऽभूत्। अधुना तावत् सन्प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः आरब्धो भवति। सप्तमे अस्मिन् पाठे तदेव रुचधातुमादाय नाम तस्यैव रूपाणि अस्माभिः नाम स रुचधातोः सनः कित्वा भावपक्षे लघुपदगुणे च सति रुरोचिष इति यः धातुः साधितः तद्धातोः लट आरभ्य लङं यावत् रूपाणि अस्माभिः उक्तानि विधिलिङ्ग आरभ्य रूपाणि वक्तव्यानि सन्ति। तत्र विधिलिङ्गे रुरोचिषेत रुरोचिषेयातां रुरोचिषेरन् रुरोचिषेथाः रुरोचिषेयाथां रुरोचिषेध्वं रुरोचिषेय रुरोचिषेवहि रुरोचिषेमहि। आशीर्लिङ्गे रुरोचिषिशीष्ट रुरोचिषिशीष्ट रुरोचिषिषीयास्तां रुरोचिषिषीयासुः नैव रुरोचिषिषीरन् रुरोचिषिशीष्ठाः रुरोचिषिषीयास्थां रुरोचिषिषीय रुरोचिषिषीय नैव बहुवचने रुरोचिषिषीध्वम् उत्तमपुरुषे रुरोचिषिषीय रुरोचिषिषीवहि रुरोचिषिषीमहि। लुङि अरुरोचिषिष्टा अरुरोचिषिषाताम् अरुरोचिषिषता अरुरोचिषिष्ठाः अरुरोचिषिषाथाम् अरुरोचिषिध्वम् अरुरोचिषिषि नैव अरुरोचिषि अरुरोचिष्वहि अरुरोचिष्महि। लृङि अरुरोचिषिष्यत् नैव अरुरोचिषिष्यत अरुरोचिषिष्येताम् अरुरोचिषिष्यन्त अरुरोचिषिष्यः नैव अरुरोचिषिष्यथाः अरुरोचिषिष्येथाम् अरुरोचिषिष्यध्वम् अरुरोचिषिष्ये अरुरोचिषिष्यावहि अरुरोचिषिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे इदानीम् इकारोपधस्य उदाहरणम् अथवा इकारोपधं धातुं पुरस्कृत्य सूत्रस्य उदाहरणं प्रस्तूयमानमस्ति ग्रन्थकारेण। तत्र मूले लिलिखिषति इति एकं रूपमस्ति, लिलेखिषति इति च अपरं रूपं भवति। तदेव अत्र लिखधातुः भवति। सः हलादिरपि अस्ति, इदुपधोऽपि अस्ति, रलन्तोऽपि अस्ति, ततः च परतः तत्र सन् सेट् यः वर्तते तस्य तत्र किद्वद्भावः भवति, एवं खलु। अतः लिलिख सा लिलिख इसा इत्यवस्थायां लघुपदगुणः कित्वा न भवति। लिलिखिसा षत्वे लिलिखिषा इति रूपं तत्र भवति। तत्र पूर्ववत्सनः नाम अयं धातुः लिखधातुः परस्मैपदी, अतः सन्नन्तरूपाणि अपि परस्मैपदिनी एव अत्र भवन्ति। तत्र लटि लिलिखिषति लिलिखिषतः लिलिखिषन्ति लिलिखिषसि लिलिखिषथः लिलिखिषतः लिलिखिषामि लिलिखिषावः लिलिखिषामः इति। तत्र लिलिखिषाञ्चकार लिलिखिषाञ्चक्रतुः लिलिखिषाञ्चक्रुः लिलिखिषाञ्चकर्थ लिलिखिषाञ्चक्रतुः लिलिखिषाञ्चक्र लिलिखिषाञ्चकार लिलिखिषाञ्चकर लिलिखिषाञ्चकृव लिलिखिषाञ्चकृम। भूलिटि लिलिखिषां बभूव लिलिखिषां बभूवतुः लिलिखिषां बभूवुः लिलिखिषां बभूविथ लिलिखिषां बभूवथुः लिलिखिषां बभूव लिलिखिषां बभूव लिलिखिषां बभूविव लिलिखिषां बभूविम। असिलिटि
लिलिखिषामास लिलिखिषामासतुः लिलिखिषामासुः लिलिखिषामासिथ लिलिखिषामासतुः लिलिखिषामास लिलिखिषामास लिलिखिषामासिव लिलिखिषामासिम लुटि लिलिखिषिता लिलिखिषितारौ लिलिखिषितारः लिलिखिषितासि लिलिखिषितास्थः लिलिखिषितास्थ लिलिखिषितास्मि लिलिखिषितास्वः लिलिखिषितास्मः। ततः लृट् अग्रे लकारः भवति। तत्र लिलिखिशिष्यति लिलिखिशिष्यतः लिलिखिशिष्यन्ति लिलिखिशिष्यसि लिलिखिशिष्यथः लिलिखिशिष्यथ लिलिखिशिष्यामि लिलिखिशिष्यावः लिलिखिशिष्यामः इति इमानि रूपाणि भवन्ति। लोटि लिलिखिषतु लिलिखिषतात् लिलिखिषतां लिलिखिषन्तु लिलिखिषः लिलिखिष लिलिखिषतात् लिलिखिषतं लिलिखिषत लिलिखिषाणि लिलिखिषाव लिलिखिषाम। ततः अग्रे लङ्लकारः भवति। तत्र अलिलिखिषत् अलिलिखिषताम् अलिलिखिषन् अलिलिखिषत्था अलिलिखिषः अलिलिखिषः अलिलिखिषत्तम् अलिलिखिषत अलिलिखिषम् अलिलिखिषाव अलिलिखिषाम। विधिलिङि लिलिखिषयत् लिलिखिषयतां लिलिखिषययुः लिलिखिषयः लिलिखिषयतं लिलिखिषयत लिलिखिषेयं लिलिखिषेव लिलिखिषेम। आशीलिङि लिलिखिष्यात् लिलिखिष्यास्तां लिलिखिष्यासुः लिलिखिष्याः लिलिखिष्यास्तं लिलिखिष्यास्त लिलिखिष्यासं लिलिखिष्यास्व लिलिखिष्यास्म। लुङि अलिलिखिषीत् अलिलिखिशिष्टा अलिलिखिशिष्टाम् अलिलिखिशिषुः एवम् अलिलिखिषीः अलिलिखिशिष्टम् अलिलिखिशिष्ट अलिलिखिशिषम् अलिलिखिशिष्व अलिलिखिशिष्म। लृङि अलिलिखिशिष्यत् अलिलिखिशिष्यताम् अलिलिखिशिष्यन् अलिलिखिशिष्यः अलिलिखिशिष्यम् अलिलिखिशिष्य अलिलिखि पुनः वदामि मध्यमपुरुषे अलिलिखिशिष्यः अलिलिखिशिष्यतम् अलिलिखिशिष्यत अलिलिखिशिष्यम् अलिलिखिशिष्याव अलिलिखिशिष्याम। सम्यक्। ततः इमानि तु सनः कित्वपक्षे। इदानीं सनः कित्वा भावपक्षे लघुपदगुणे च सति लिलेखिष इति धातुः भवति। अत्र लटि लिलेखिषति लिलेखिषतः लिलेखिषन्ति लिलेखिषति लिलेखिषथः लिलेखिषतः लिलेखिषामि लिलेखिषावः लिलेखिषामः। लिटि लिलेखिषाञ्चकार लिलेखिषाञ्चकृतुः लिलेखिषाञ्चक्रुः लिलेखिषाञ्चकर्थ लिलेखिषाञ्चकृतुः लिलेखिषाञ्चक्र लिलेखिषाञ्चकार लिलेखिषाञ्चकर लिलेखिषाञ्चकृव लिलेखिषाञ्चकृम। ततः असि लिटि लिलेखिषामास लिलेखिषामासतुः लिलेखिषामासुः लिलेखिषामासिथ लिलेखिषामासतुः लिलेखिषामास लिलेखिषामास लिलेखिषामासिव लिलेखिषामासिम। भूलिटि लिलेखिषां बभूव लिलेखिषां बभूवतुः लिलेखिषां बभूवुः लिलेखिषां बभूविथ लिलेखिषां बभूवथुः लिलेखिषां बभूव लिलेखिषां बभूव लिलेखिषां बभूविव लिलेखिषां बभूविम। लुटि लिलेखिषिता लिलेखिषितारौ लिलेखिषितारः लिलेखिषितासि लिलेखिषितास्थः लिलेखिषितास्थ लिलेखिषितास्मि लिलेखिषितास्वः लिलेखिषितास्मः। लृटि लिलेखयिष्यति लिलेखयिष्यतः लिलेखयिष्यन्ति लिलेखयिष्यसि लिलेखयिष्यथः लिलेखयिष्यथ लिलेखयिष्यामि लिलेखयिष्यावः लिलेखयिष्यामः। लोटि लिलेखिषतु लिलेखिषतात् लिलेखिषतां लिलेखिषन्तु लिलेखिष लिलेखिषतात् लिलेखिषतं लिलेखिषत लिलेखिषाणि लिलेखिषाव लिलेखिषाम। ततः लङि अलिलेखिषत् अलिलेखिषताम् अलिलेखिषन् अलिलेखिषः अलिलेखिषतम् अलिलेखिषत अलिलेखिषम् अलिलेखिषाव अलिलेखिषाम। विदृङि लिलेखिषेत् लिलेखिषेतां लिलेखिषेयुः
लिलेखिषेः लिलेखिषेतं लिलेखिषेत लिलेखिषेयं लिलेखिषेव लिलेखिषेयं लिलेखिषेव लिलेखिषेम आशीलिङ्गि लिलेखिष्यात् लिलेखिष्यास्तां लिलेखिष्यासुः लिलेखिष्याः लिलेखिष्यास्तं लिलेखिष्यास्त लिलेखिष्यासं लिलेखिष्यास्व लिलेखिष्यास्म लुङि अलिलेखिषीत् अलिलेखिशिष्टाम् अलिलेखिशिषुः अलिलेखिषीः अलिलेखिशिष्टम् अलिलेखिशिष्ट अलिलेखिशिषम् अलिलेखिशिष्व अलिलेखिशिष्म लृङि अलिलेखिशिष्यत् अलिलेखिशिष्यताम् अलिलेखिशिष्यन् अलिलेखिशिष्यः अलिलेखिशिष्यतम् अलिलेखिशिष्यत अलिलेखिशिष्यम् अलिलेखिशिष्याव अलिलेखिशिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे पृच्छति रलः किं दिदे विशति दिदे विशति इत्यत्र दिवु धातुः वर्तते षण्विकरणः दीव्यति दीव्यति दीव्यतः दीव्यन्ति इत्यादि रूपाणि साधितानि खलु अयं हलादिरपि अस्ति इदुपदोऽपि अस्ति परन्तु रलन्तो नास्ति वा न वा वकारान्तः वकारश्च रल् प्रत्याहारात् बहिर्भूतः अतः तत्र अतैव सनः कित्तुं न भवति इति कृत्वा लघुपदगुणः दिदेव् इस इत्यवस्थायां लघुपदगुणः भवति दिदेविस एवं किल षत्वे सति दिदेविष इति धातुः अत्र सन्नन्तः सिद्धो भवति अस्य लटि दिदे विशति दिदे विशतः दिदे विशन्ति दिदे विशसि दिदे विशथः दिदे विशथ दिदे विशामि दिदे विशावः दिदे विशामः लिटि दिदे विशाञ्चकार दिदे विशाञ्चक्रतुः दिदे विशाञ्चक्रुः दिदे विशाञ्चकर्थ दिदे विशाञ्चक्रतुः दिदे विशाञ्चक्र दिदे विशाञ्चकार दिदे विशाञ्चक्र दिदे विशाञ्चकृप दिदे विशाञ्चकृम भुविलिटि दिदे विशां बभूव दिदे विशां बभूवतुः दिदे विशां बभूवुः दिदे विशां बभूविथ दिदे विशां बभूवथुः दिदे विशां बभूव दिदे विशां बभूव दिदे विशां बभूविव दिदे विशां बभूविम असिलिटि दिदे विशामास दिदे विशामासतुः दिदे विशामासुः दिदे विशामासिथ दिदे विशामासथुः दिदे विशामासुः दिदे विशामास उत्तमपुरुषे दिदे विशामास दिदे विशामासिव दिदे विशामासिम लुटि दिदे विशिता दिदे विशितारौ दिदे विशितारः दिदे विशितासि दिदे विशितास्थः दिदे विशितास्थ दिदे विशितास्मि दिदे विशितास्वः दिदे विशितास्मः लृटि दिदे विशिष्यति दिदे विशिष्यतः दिदे विशिष्यन्ति दिदे विशिष्यसि दिदे विशिष्यथः दिदे विशिष्यथ दिदे विशिष्यामि दिदे विशिष्यावः दिदे विशिष्यामः लोटि दिदे विशतु दिदे विशतात् दिदे विशतं दिदे विशता दिदे विषाणि दिदे विषाव मध्यमपुरुषे दिदे विष दिदे विशतात् दिदे विशतं दिदे विशत दिदे विषाणि दिदे विषाव दिदे विषाम लुङि अदिदे विषत् अदिदे विषताम् अदिदे विषन् अदिदे विषः अदिदे विशतम् अदिदे विशत अदिदे विषम् अदिदे विषाव अदिदे विषाम विद्रिङि दिदे विषेत् दिदे विषेतां दिदे विषेयुः दिदे विषेः दिदे विषेतं दिदे विषेत दिदे विषेयं दिदे विषेव दिदे विषेम आशीलिङ्गि दिदे विष्यात् दिदे विष्यास्तां दिदे विष्यासुः दिदे विष्याः दिदे विष्यास्तं दिदे विष्यास्त दिदे विष्यासं दिदे विष्यास्व दिदे विष्यास्म ततः लुङि अदिदे विषीत् अदिदे विशिष्टाम् अदिदे विशिषुः अदिदे विषेः अदिदे विशिष्टम् अदिदे विशिष्ट अदिदे विशिषम् अदिदे विशिष्व अदिदे विशिष्म लृङि अधिविशिष्यत् अधिविशिष्यताम् अधिविशिष्यन् अधिविशिष्यः अधिविशिष्यतम् अधिविशिष्यत अधिविशिष्यम् अधिविशिष्याव अधिविशिष्याम नैव अदि सन्नन्तः धातुः भवति अत्र दिदे विष इति खलु दिदे विष तर्हि अदिदिवे तत्र लृङि रूपाणि अदिदे विशिष्यत् एवम् अदिदे विशिष्यत् अदिदे विशिष्यताम् अदिदे विशिष्यन् अदिदे विशिष्यः अदिदे विशिष्यतम् अदिदे विशिष्यत अदिदे विशिष्यम् अदिदे विशिष्याव अदिदे विशिष्याम एवं किल ततः
अग्रे पृच्छते किं व्युपधात् किं विवर्तिषते इति। समीचीनं। वृतु वर्तने, वृतु इति तस्य अवशिष्यते। अयं धातुः हलादिरपि अस्ति, रलन्तोऽपि अस्ति, परन्तु व्युपधः नास्ति। अयं तु ऋदुपधः वर्तते। अतः वुवृत् ईस इत्यवस्थायां प्रकृते गुणः भवत्येव। विवर्त इस, विवर्तिस षत्वे सति विवर्तिष इति रूपं भवति। वृधातुः परस्मैपदी क्षन्तव्य आत्मनेपदी, अतः पूर्ववत्सनः इति नियमेन सन्नन्तादपि आत्मनेपदम् एव अत्र भवति। अतः लटि तत्र रूपाणि भवन्ति। विवर्तिषते, विवर्तिषेते, विवर्तिषन्ते, विवर्तिषसे, विवर्तिषेथे, विवर्तिषद्धे, विवर्तिषे, विवर्तिषि, विवर्तिष्वहे, नैव विवर्तिषे, विवर्तिषावहे, विवर्तिषामहे इति लटि। लिटि विवर्तिषाञ्चक्रे, विवर्तिषाञ्चक्राते, विवर्तिषाञ्चक्रिरे, विवर्तिषाञ्चकृषे, विवर्तिषाञ्चक्राथे, विवर्तिषाञ्चक्रिड्ढे, विवर्तिषाञ्चक्रे, विवर्तिषाञ्चक्रिवहे, विवर्तिषाञ्चक्रिमहे। भुविलिटि विवर्तिषां बभूव, विवर्तिषां बभूवतुः, विवर्तिषां बभूवुः, विवर्तिषां बभूविथ, विवर्तिषां बभूवथुः, विवर्तिषां बभूव, विवर्तिषां बभूव, विवर्तिषां बभूविव, विवर्तिषां बभूविम। असिलिटि विवर्तिषामास, विवर्तिषामासतुः, विवर्तिषामासुः, विवर्तिषामासिथ, विवर्तिषामासथुः, विवर्तिषामास, विवर्तिषामास, विवर्तिषामासिव, विवर्तिषामासिम। ततः लुटि विवर्तिषिता, विवर्तिषितारौ, विवर्तिषितारः, विवर्तिषितासे, विवर्तिषितासाथे, विवर्तिषिताद्वे, विवर्तिषिताहे, विवर्तिषितास्वहे, विवर्तिषितास्महे। लृटि विवर्तिशिष्यते, विवर्तिशिष्येते, विवर्तिशिष्यन्ते, विवर्तिशिष्यसे, विवर्तिशिष्येथे, विवर्तिशिष्यद्वे, विवर्तिशिष्ये, विवर्तिशिष्यावहे, विवर्तिशिष्यामहे। ततः लोटि विवर्तिषतां, विवर्तिषतां, विवर्तिषेतां, विवर्तिषन्तां, विवर्तिषस्व, विवर्तिषेथां, विवर्तिषध्वं, विवर्तिषै, विवर्तिषावहै, विवर्तिषामहै। ततः लङि अविवर्तिषता, अविवर्तिषेताम्, अविवर्तिषन्त, अविवर्तिषथाः, अविवर्तिषेथाम्, अविवर्तिषध्वम्, अविवर्तिषे, अविवर्तिषावहि, अविवर्तिषामहि। विधिलिङि लङि उक्तानि विधिलिङि विवर्तिषयता, विवर्तिषेयातां, विवर्तिषेरन्, विवर्तिषेथाः, विवर्तिषेयाथां, विवर्तिषेध्वं, विवर्तिषेया, विवर्तिषेवहि, विवर्तिषेमहि। ततः लुङि विवर्तिशिशीष्ट, विवर्तिशिशीयास्तां, विवर्तिशिशीरन्, विवर्तिशिशीष्ठाः, विवर्तिशिशीयास्थां, विवर्तिशिशीड्वं, विवर्तिशिशीय, विवर्तिशिशीवहि, विवर्तिशिशीमहि। लुङि अविवर्तिशिष्ट, अविवर्तिशिषाताम्, अविवर्तिशिषता, अविवर्तिशिष्ठाः, अविवर्तिशिषाथाम्, अविवर्तिशिड्वम्, अविवर्तिशिषि, अविवर्तिशिष्वहि, अविवर्तिशिष्महि। लृङि अविवर्तिशिष्यता, अविवर्तिशिष्येताम्, अविवर्तिशिष्यन्त, अविवर्तिशिष्यथाः, अविवर्तिशिष्येथाम्, अविवर्तिशिष्यध्वम्, अविवर्तिशिष्ये, अविवर्तिशिष्यावहि, अविवर्तिशिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे पृच्छति हलादेः किम् एषि शिषति इति। तत्र व्याख्याता कथयति इष धातोः सन् इट् इष स। इष धातुः अयम् इदुपधोऽपि अस्ति, रलन्तोऽपि अस्ति, परन्तु हलादिः नास्ति। तदेव कथयति अग्रे हलादित्वाभावेन कित्वाभावाद् गुणे एष इस इति स्थिते अजादेर्द्वितीयस्य इति षिस् इत्यस्य द्वित्वे हलादिशेषे सनः षत्वे रूपम्। हलादिशेषे इत्यादिकं कृत्वा कः धातुः सिद्धः भवति एषि शिषा, एषि शिषा इति सन्नन्तः धातुः अत्र सिद्धो भवति। समीचीनम्। अस्य रूपाणि वदामः, ततः अत्र कः विचारः सैद्धान्तिकः चर्चमानः अस्ति तत् पश्चात् पश्यामः। लटि एषि शिषति, एषि शिषतः, एषि शिषन्ति, एषि शिषसि, एषि शिषथः, एषि शिषथ, एषि शिषामि, एषि शिषावः, एषि शिषामः। ततः लिटि
एषि शिशाञ्चकार एषि शिशाञ्चक्रतुः एषि शिशाञ्चक्रुः एषि शिशाञ्चकर्थ एषि शिशाञ्चक्रतुः एषि शिशाञ्चक्र एषि शिशाञ्चकार एषि शिशाञ्चकर एषि शिशाञ्चकृव एषि शिशाञ्चकृम बहुलिटि एषि शिशां बभूव एषि शिशां बभूवतुः एषि शिशां बभूवुः एषि शिशां बभूविथ एषि शिशां बभूवतुः एषि शिशां बभूव एषि शिशां बभूव एषि शिशां बभूविव एषि शिशां बभूविम असिलिटि एषि शिशामास एषि शिशामासतुः एषि शिशामासुः एषि शिशामासिथ एषि शिशामासतुः एषि शिशामास एषि शिशामास एषि शिशामासिव एषि शिशामासिम ततः लुटि एषि शिशिता एषि शिशितारु एषि शिशितारः एषि शिशितासि एषि शिशितास्थः एषि शिशितास्थ एषि शिशितास्मि एषि शिशितास्वः एषि शिशितास्मः दृढि एषि शिशिष्यति एषि शिशिष्यतः एषि शिशिष्यन्ति एषि शिशिष्यसि एषि शिशिष्यथः एषि शिशिष्यथः एषि शिशिष्यामि एषि शिशिष्यावः एषि शिशिष्यामः लोटि एषि शिशतु एषि शिशतात् एषि शिशताम् एषि शिशन्तु एषि शिशः एषि शिशतम् एषि शिशतात् एषि शिशतम् एषि शिशत एषि शिशाणि एषि शिशाव एषि शिशाम लङि आडजादीनाम् आटश्चिति स्मर्तव्यम् ऐशिषत् ऐषि शिषत् ऐषि शिषत् ऐषि शिशताम् ऐषि शिशन् ऐषि शिशः ऐषि शिशतम् ऐषि शिशत ऐषि शिशम् ऐषि शिशाव ऐषि शिशाम विधिलिङ्गि एषि शिशेत् एषि शिशेताम् एषि शिशेरन् एषि शिशेः एषि शिशेः एषि शिशेताम् एषि शिशेद्धुम् एषि शिशेयम् एषि शिशेव एषि शिशेम ततः आशीलिङ्गि एषि शिष्यात् एषि शिष्यास्ताम् एषि शिष्यासुः एषि शिष्याः एषि शिष्यास्तम् एषि शिष्यास्त एषि शिष्यासम् एषि शिष्यास्व एषि शिष्यास्म एवं खलु ततः लुङि ऐषि शीशीत् ऐषि शीशिष्टाम् ऐषि शीशिशुः ऐषि शीः ऐषि शीशिष्टम् ऐषि शीशिष्ट ऐषि शीशिष्षम् ऐषि शीशिष्व ऐषि शीशिष्म लृङि ऐषि शीशिष्यत नैव ऐषि शीशिष्यत् ऐषि शीशिष्यताम् ऐषि शीशिष्यन् एवं खलु ऐषि शिशिष्यः ऐषि शिशिष्यतम् ऐषि शिशिष्यत ऐषि शिशिष्यम् ऐषि शिशिष्याव ऐषि शिशिष्याम इति इमानि अत्र रूपाणि भवन्ति अत्र इदानीं कश्चन विचारः उच्यते नन्विह सत्यपि कित्वे नित्यत्वात् परमपि गुणं बाधित्वा शिस् इत्यस्य द्वित्वे एवं खलु नन्विह सत्यपि कित्वे नित्यात् परमपि गुणं बाधित्वा नित्यत्वात् परमपि गुणं बाधित्वा शिस् इत्यस्य द्वित्वे धात्ववयवस्य इकारस्य उपधात्वाभावादेव गुणाप्रसक्तेः हलादेः इति व्यर्थम् एवं खलु नाम तत्र ईषधातोः नाम इषु इच्छायामेव तथापि एष्टुम् इच्छति नाम इच्छां कर्तुम् इच्छति इत्येतस्मिन् अर्थे एते प्रयोगाः अस्माभिः साधिताः तत्र उच्यमानमस्ति तत्र वस्तुतः पूर्वं का प्रक्रिया उक्ता ईषधातोः सन् इट् एवं खलु इष् इस हलादित्वाभावात् कित्वात् गुणाभावे एष इस एषि नाम एष इस् इत्यवस्थायां तदेव एष इसति इति स्थिते अजादेर्द्वितीयस्य इति शिस् इत्यस्य द्वित्वे हलादिशेषे सनः सत्वम् इत्यादिकं सर्वं तद् या रूपसिद्धिः उक्ता सा क्रमेण बुद्धौ स्थापनीया तत्र उच्यमानमस्ति नन्विह सत्यपि कित्वे नित्यत्वात् परमपि गुणं बाधित्वा शिस् इत्यस्य द्वित्वे नाम गुणं प्रबाध्य आदौ नित्यतया द्वित्वं प्रवर्तेत तथा चेत् कथं स्थितिः स्यात् शिस् नाम इ शिस् नाम शिस् इत्यस्य द्वित्वे धात्ववयवस्य इकारस्य उपधात्वाभावादेव एवं नाम शिस् इत्यस्य द्वित्वं भविष्यति तर्हि स्थितिः का भविष्यति इ शिस् इस तर्हि धातोः यः इकारः अस्ति सः तु इकारः उपधात्वं न लभते खलु
अभावात् गुणाप्रसक्तेः हलादेरिति व्यर्थं। तर्हि गुणः एव न प्रवर्तते, तर्हि हलादेः सूत्रे किमर्थं निवेशनीयम्? एवमेव तत्र अजन्तेषु धातुषु सर्वत्र चिन्तनीयम् इत्यतः आह इह नित्यमपि द्वित्वं गुणेन बाध्यते इति एवं खलु मूले उक्तं खलु इह नित्यमपि द्वित्वं गुणेन बाध्यते उपधाकार्यं हि द्वित्वात् प्रबलं कथयति कुदित्यतः उपधाकार्यं हि द्वित्वात् प्रबलम् इति। तच्च कुदित्यत आह ओणेरिति ओणेर्ऋदितकरणस्य सामान्यापेक्षज्ञापकत्वात्। तत्र ओणेर्ऋदितकरणं ज्ञापकं भवति। तत्र पूर्वमुक्तं खलु किं सिद्धान्तः पूर्वं पठितः खलु, नाम एकं ज्ञापकं तत्र अस्माभिः णिच् प्रकरणे साधितं खलु, किं तद् बहिरङ्गोऽप्युपधारस्वो द्वित्वात् प्रागेव इति तादृशं ज्ञापकं, परन्तु तस्य ज्ञापकस्य नाम सामान्यापेक्षत्वं भवति इति तदेव कथयति। नन्विह सत्यपि कित्वे नित्य अस्तु एतत् जातं खलु। किं कथयति हलादेरिति व्यर्थमित्यतः ततः कथयति इह नित्यमपि द्वित्वं गुणेन बाध्यते इति आह ततः उक्तं कुदित्यतः उपधाकार्यं हि द्वित्वात् प्रबलं, नाम उपधाकार्यं यद् वर्तते तद् द्वित्वात् प्रबलं भवति, नाम द्वित्वापेक्षा प्राबल्यं भजते। तत्र कारणमुक्तं तच्च कुत इत्यतः ओणेरिति, नाम ओणेरिदित्करणस्य सामान्यापेक्षज्ञापकत्वात्, नाम ओणेः रिदितकरणसामर्थ्यात् यः सिद्धान्तः पूर्वम् अस्माभिः बहिरङ्गोऽप्युपधाहरस्वः द्वित्वात् प्रागेव इति यदुक्तं तद्वद् प्रकृते अपि बहिरङ्गोऽपि उपधा गुणः द्वित्वात् प्रागेव प्रवर्तते। एवं खलु, नाम गुणेन द्वित्वं बाध्यते। तर्हि तत्र तु उपधाहरस्वप्रसङ्गः, अत्र तु उपधा गुणप्रसङ्गः। बहिरङ्गोऽप्युपधाहरस्वः तत्र गुणेन बाध्यते इत्युक्तं खलु। बहिरङ्गोऽप्युपधाहरस्वः परेण बाध्यते इति तत्र ज्ञापकमुच्यते खलु, तदेव तत्र कथयति ओणेः रिदित्करणस्य ज्ञापकत्वात् इत्यन्वयः कथयति। तथा हि ओण्डृधातोः ण्यन्ताल् लुङि चङिणौ उपधायाः इति ह्रस्वस्य नाग्लोविषासृजुताम् इति निषेधे सति ओणि अत इति स्थिते णि इत्यस्य द्वित्वे मा भवान् ओणिणतिथि रूपम्। एवं खलु, अत्र उपधाह्रस्वनिषेधार्थम् ओणेः रिदितकरणम्। उपधाह्रस्वे कृते तु उण् इ अत इति स्थिते णि इत्यस्य द्वित्वे मा भवान् उणिणतिथि स्यात्, ओकारो न श्रूयेत इति स्थितिः। यदि तु नित्यत्वात् उपधाह्रस्वात् प्रागेव ओण इ अत इत्यस्यां दशायां द्वित्वं स्यात् तदा ओकारस्य उपधात्वाभावादेव ह्रस्व अप्रसक्तेस्तन्निषेधार्थं रिदितकरणमनर्थकं स्यात्। क्व ओण्डृ इत्यत्र वा न वा? तस्मात् उपधाह्रस्वात्मकम् उपधाकार्यं द्वित्वात् प्रबलमिति विज्ञायते इत्यर्थः। एवं खलु, अयं विचारः पूर्वं पठितः अस्ति अस्माभिः णन्तप्रकरणे। अत्र किञ्चिदिव ततः किञ्चिदिव अधिकः विचारः अस्ति। समानः एव विचारः पूर्वम् अस्माभिः चर्चितः अस्ति। तत्र कथयति ननु भवतु उपधाह्रस्वः द्वित्वात् प्रबलः, कृते तु उपधा गुणः प्रकृते तु उपधा गुणः द्वित्वात् प्रबलः स्यात् इत्यतः आह सामान्यापेक्षेति। उपधाह्रस्वः उपधा गुणः, तत्र पूर्वं किं पठितम् अस्माभिः उपधा बहिरङ्गोऽप्युपधाह्रस्वः द्वित्वात् प्रागेव इति खलु ज्ञापकं। तर्हि अत्र तु उपधागुणः द्वित्वात् प्रागेव प्रवर्तते। तर्हि तत्र नाम इदं ज्ञापकं यत् स्वीकृतं तत्र तु उपधाह्रस्वः द्वित्वात् प्रबलः इत्युच्यते। प्रकृते तु उपधाह्रस्वविषयः नास्ति खलु, प्रकृते उपधागुणविषयः अस्ति खलु, तदेव अग्रे कथयति। प्रकृते तु उपधागुणः कथं द्वित्वात् प्रबलः स्यात् इत्यतः आह सामान्यापेक्षेति। मूले उक्तं खलु सामान्यापेक्षज्ञापकत्वात्। एवं किल कथयति उपधाह्रस्वस्य उपधाकार्यत्वेन रूपेण उपधाह्रस्वस्य उपधाकार्यत्वेन रूपेण द्वित्वात् प्राबल्यविज्ञानात् इत्यर्थः। एवं खलु, नाम उपधाह्रस्वः इति उपधाकार्यम् अस्ति। तर्हि उपधाह्रस्वः इति यथा उपधासम्बद्धं कार्यम् अस्ति तद्वत् उपधागुणाख्यम् अपि अथवा उपधागुणरूपमपि कार्यं यद् वर्तते उपधाकार्यमेव, तादृश गुणपरके उपधाकार्ये अपि अथवा गुणसदृशे उपधाकार्ये अपि इदं ज्ञापकं प्रवर्तते एव इति भावः कथयति। वस्तुतस्तु नौचङ्गी उपधायाः ह्रस्वः इति सूत्रे यदयम् ओणिं रिदितं करोति तज्ज्ञापयति द्विर्वचनात् ह्रस्वं बलीयः
इति भाष्ये विशिष्य उपधाह्रस्वग्रहणात् सामान्यापेक्षत्वं ज्ञापकस्य चिन्त्यम् इति शब्देन्दुशेखरे प्रपञ्चितम्। अस्तु, शब्देन्दुशेखरे अत्र ऊर्ध्वम् इतोपि विचाराः वर्तन्ते, ते विचाराः उद्ग्रन्थे एव द्रष्टुं शक्यन्ते। प्रकृते दीक्षितमतानुसारेण यथा बहिरङ्गोऽप्युपधाह्रस्वः द्वित्वात् प्रागेव प्रवर्तते इति यत् पूर्वमुक्तं तद्वद् तस्य एव ओणेः रिदित्करणस्य सामान्यापेक्ष नाम इति ओणेः रिदित्करणसामर्थ्यात् यः सिद्धान्तः बहिरङ्गोऽप्युपधाह्रस्वः द्वित्वात् प्रागेव प्रवर्तते इति यः सिद्धान्तः ज्ञापितः तस्य सामान्यापेक्षत्वात् तत्र प्रकृते बहिरङ्गोऽपि उपधागुणः अथवा उपधागुणः यः अस्ति सः उपधागुणः द्वित्वात् प्रागेव प्रवर्तते, अन्यथा ओणेः रिदित्करणं व्यर्थं स्यात् इति सः तज्ज्ञापकत्वं प्रकृतेऽपि प्रवर्तते इति। परन्तु नागेशस्तु तत्र युक्त्यन्तरेण साधयति, भाष्यस्य अन्यः एव आशयः वर्तते इति कथयति। तत्सर्वम् उद्ग्रन्थे अस्ति। दीक्षितमतानुसारेण तु अत्र स्पष्टता नाम अस्य स्पष्टतया ज्ञायते एव, नाम सः एतद् ज्ञापकं यथा उपधाह्रस्वपक्षे स्वीकरोति तद्वत् उपधा गुणपक्षे अपि स्वीकरोति इति भावः इति कश्चन विशिष्टः विचारः सैद्धान्तिकः अत्र वर्तते। मन्ये अस्य सिद्धान्तस्य अवगमने क्लेशो न स्यात्, यतोहि अस्माभिः निच् प्रकरणे अयं नाम हेतुमण्णिच् प्रकरणे अयं सिद्धान्तः सूक्ष्मतया विचारितः अस्ति। अतः समीचीनम्। इदानीं तत्र सनासम्बन्धः वर्तते। इटः तत्रापि इड् विकल्पस्य इत्येतदर्थम् अष्टाध्याय्याः इट् प्रकरणं प्रविष्टवान् ग्रन्थकारः। नाम तत् शैली अथवा वैशिष्ट्यम् अस्ति खलु ग्रन्थकारस्य, तत्तत् प्रकरणस्थं तं विषयम् अष्टाध्याय्याम् उक्तं सर्वमपि आनीय एकत्र प्रकरणे स्थापयति। इदानीं सनः अस्माभिः बहुविधरीत्या पूर्वं पाठः कृतः। क्वचित् सनिपरतः नाम नियमः दृष्टः सन्सम्बद्धः, क्वचित् सन्निपरतः दीर्घः भवति, क्वचित् विकल्पेन भवति, क्वचित् कित्वं भवति, क्वचित् कित्वं न भवति इत्यादिकं तत्सर्वं सन्वद्भावपक्षे च कार्याणि तु वयं शृण्वन्तः एव स्मः। इदानीं सनः इड्विकल्पः उच्यमानः वर्तते। तदर्थं तत्र अग्रे अधुना सूत्रं पठ्यते। व्याख्याता इङ्गितं करोति सनिवन्तर्ध मूल्यसूत्रं पठामः। सनिवन्तर्धभ्रश्जदम्भुश्रीश्रूयूर्णुभरज्ञपिधना इत्यस्ति। तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। प्रकृते सनिवन्तर्धभ्रश्जदम्भुश्रूयूर्णुभरज्ञपिधनाम् इति षष्ठ्यन्तं षष्ठीविभक्तेः बहुवचनान्तं भवति। ततः एकमेव पदमस्ति सूत्रे। नैव एकं नास्ति, क्षन्तव्यः। सूत्रे तु त्रीणि पदानि सन्ति। सनि इति एकम्, एवं किल, अपि च इव इत्यतः आरभ्य द्वितीयं पदं भवति। तत्र इवन्तर्धभ्रश्जदम्भुश्रूयूर्णुभरज्ञपिसनाम् इति द्वितीयं पदम् अस्ति। तत् षष्ठीबहुवचनान्तं। प्रथमं पदं सनि इति तत्तु सप्तम्यन्तम् अस्ति एव। कथं विग्रहः कर्तव्यः? इवन्त इत्यत्र विग्रहः ज्ञेयः। कथम्? इव अन्ते येषां ते इवन्ताः। सम्यक्। इवन्ताश्च तद् व्याख्याता कथयति सनि इवन्त इति छेदः। व्याख्याता सरलतया कथयन्नस्ति। सनि इवन्त इति छेदः, नाम सनि इति पृथक् पदम् इव इत्यतः आरभ्य च भिन्नं पदं कथयति। इवन्त हृदः बृहस्ज दम्भु श्रु यु ऊर्णु भर ञपि सन् येषां दन्तः।
नाम इतरेतरयोगद्वन्द्वः भवति इति बहवः। इवन्ताश्च ऋधश्च भ्रजश्च दम्भुश्च श्रुश्च सृच युश्च ऊर्णुश्च भरश्च ज्ञपिश्च। तत्र इवन्तर्दभ्रश्च दम्भुश्रुश्रू भरज्ञपि सनः तेषां इवन्तर्धभ्रश्च दम्भुश्रुयूर्णभरज्ञपि सनाम्। एवं रीत्या अत्र षष्ठीविभक्तेः बहुवचनान्तम् इदं पदं भवति। व्याख्याता कथयति इव अन्ते येषान्ते इवन्ताः। अस्तु, कथयति स्वरति इत्यतः, नाम स्वरति सूति सूयति धुञोदितो वा इत्यतः वेति नाम वा इति इण्निष्ठायाम् इत्यतः इड् इति च अनुवर्तते। तदाह इवन्तेभ्य इत्यादि मूले सूत्रार्थः द्रष्टव्यः। इवन्तेभ्यः ऋधादिभ्यश्च सनः इडु वा स्यात् इत्युच्यते। समीचीनम्। इदानीं तत्र सनः इट् अत्र विकल्पेन साध्यमानः वर्तते। अतः रूपद्वयम् अस्माभिः साधनीयमस्ति। दुद्यूषति दिदेविषति। दिदेविषति अस्माभिः गतसूत्रे रलः किम् इति दलकृत्य पठनवेलायाम् इवेति इति विषयः तत्र स्फुटीकृतः। अधुना तु तावत् प्रकृते तत्र नाम रूपाणि तु वयं प्रकृते इडभावपक्षीयाणि एव वदामः। पक्षीयाणि तु रूपाणि पूर्वं सूक्तानि एव। आम्, तर्हि कथयति, किं कथयति व्याख्याता मूले च। व्याख्याता कथयति इवन्तस्य दिवधातोरुदाहरिष्यन्नाः इडभावे इति मूले पश्य। इडभावे हलन्ताच्च इति कित्वं तत्पूर्वं पठितमस्ति अस्माभिः। नाम तत्र इक्समीपात् हलः पराः झलादिः सन् कित् स्यात्, तस्य निमित्तानि अत्र सन्ति। एवं खलु। अग्रे कथयति छ्वोः षूडनुनासिकेति वस्य ऊठ्। सम्यक्। का स्थितिः जाता? दिव् सन्, ष्यन्विकरणः अयं धातुः। दिव् सन्, दिव् स, इट् अस्मिन् पक्षे नास्ति। ततः च हलन्ताच्च इत्यनेन कित्वं भवति। कित्वस्य फलं गुणः न भवति। अपि च छ्वोषूडनुनासिके इत्यनेन सूत्रेण तत्र प्रकृते छ्वोषूडनुनासिके च इति भवति सूत्रं। किमुक्तं? वस्य ऊठ्। व्याख्याता कथयति वकारस्य इत्यर्थः। का स्थितिः जाता? दि उ स यण् कथयति लकाराद् इकारस्य इति शेषः। का स्थितिः जाता? द य उ स द्यू स द्वित्वं कथयति। आम्, द्यु इति अस्ति खलु। द्यु इत्यस्य इति शेषः, नाम द्यु इत्यस्य द्वित्वं भवति। वा न वा? तत्र ऊठ् इति कृतः वर्तते खलु। तर्हि ऊठि सति तु दीर्घः ऊकारः भवति खलु। वा न वा? आम्, तर्हि का स्थितिः जायते? द्यू सा, यद् ऊठ् विहितः वर्तते। व्याख्याता यद् कथयति द्यु इत्यस्य इति शेषः, तन्न खलु युज्यते। यतो द्यू इति अस्ति, अतः व्याख्यातुः अत्र भ्रमः जातः इति अहं चिन्तयामि। यदि अहं भ्रान्तः स्यां तर्हि भवन्तः परिष्कुर्वन्तु इति प्रार्थये। यतो ऊठि सति ऊठः ऊकारस्तु दीर्घः अस्ति भोः, तस्य कथं वा ह्रस्वः अत्र भवति? द्यू स। सम्यक्। पुनः अग्रे इदमपि असङ्गतं कथयन् अस्ति। किं? द्विद्यूषति इत्यत्र कथयति। किं कथयति? अध्यनगमांसन् इति दीर्घः। सः ह्रस्वः एव नास्ति तर्हि दीर्घः कस्य कर्तव्यः भोः? ऊठालब्धः ऊकारस्तु दीर्घः अस्ति। अतः प्रकृते द्यू स इति भवेत्।
तदनन्तरं द्यू स इति भवेत्, द्यू स इति भवेत्। हलादिशेषः द्यू स, तदनन्तरं ह्रस्वः द्यू स, दुद्यूस, षत्वं दुद्यूषा इति सन्नन्तः धातुः लभ्यते। अतः व्याख्यात्रा अत्र ह्रस्व उकारः स्वीकृतः यः, सः केन आधारेण स्वीकृतः इति तु द्रष्टव्यम्। अस्तु, एवञ्च तत्र इडभावपक्षे, नाम सनिमन्तर्ध इत्यादिना इडभावपक्षे दुद्यूष इति सन्नन्तः धातुः भवति। अस्य रूपाणि वदामः। तत्र लटि दुद्यूषति, दुद्यूषतः, दुद्यूषन्ति, दुद्यूषसि, दुद्यूषथः, दुद्यूषथः, दुद्यूषामि, दुद्यूषावः, दुद्यूषामः। लिटि दुद्यूषाञ्चकार, दुद्यूषाञ्चक्रतुः, दुद्यूषाञ्चक्रुः, दुद्यूषाञ्चकर्थ, दुद्यूषाञ्चक्रतुः, दुद्यूषाञ्चक्र, दुद्यूषाञ्चकार, दुद्यूषाञ्चकर, दुद्यूषाञ्चकृव, दुद्यूषाञ्चकृम। भूलिटि दुद्यूषां बभूव, दुद्यूषां बभूवतुः, दुद्यूषां बभूवुः, दुद्यूषां बभूविथ, दुद्यूषां बभूवत्थुः, दुद्यूषां बभूव, दुद्यूषां बभूव, दुद्यूषां बभूविव, दुद्यूषां बभूविम। एवं किल। ततः असिलिटि दुद्यूषामास, दुद्यूषामासतुः, दुद्यूषामासुः, दुद्यूषामासिथ, दुद्यूषामासतुः, दुद्यूषामास, दुद्यूषामास, दुद्यूषामासिव, दुद्यूषामासिम। समीचीनं। ततः लुटि दुद्यूषिता, दुद्यूषितारु, दुद्यूषितारः, दुद्यूषितासि, दुद्यूषितासु, दुद्यूषितासि, दुद्यूषितास्थः, दुद्यूषितास्थ, दुद्यूषितास्मि, दुद्यूषितास्वः, दुद्यूषितास्मः। लृटि दुद्यूषिष्यति, दुद्यूषिष्यतः, दुद्यूषिष्यन्ति, दुद्यूषिष्यसि, दुद्यूषिष्यथः, दुद्यूषिष्यथ, दुद्यूषिष्यामि, दुद्यूषिष्यावः, दुद्यूषिष्यामः। लोटि दुद्यूषतु, दुद्यूषतात्, दुद्यूषतान्, दुद्यूषन्तु, दुद्यूषः, दुद्यूषतात्, दुद्यूषतं, दुद्यूषत, दुद्यूषाणि, दुद्यूषाव, दुद्यूषाम। लङि अदुद्यूषत्, अदुद्यूषताम्, अदुद्यूषन्, अदुद्यूषः, अदुद्यूषतम्, अदुद्यूषत, अदुद्यूषम्, अदुद्यूषाव, अदुद्यूषाम। विधिलिङि दुद्यूषेत्, दुद्यूषेतां, दुद्यूषेयुः, दुद्यूषेः, दुद्यूषेतं, दुद्यूषेत, दुद्यूषेयं, दुद्यूषेव, दुद्यूषेम। आश्लिलिङि दुद्यूष्यात्, दुद्यूष्यास्तां, दुद्यूष्यासुः, दुद्यूष्याः, दुद्यूष्यास्तं, दुद्यूष्यास्त, दुद्यूष्यासं, दुद्यूष्यास्व, दुद्यूष्यास्म। लुङि अदुद्यूषीत्, अदुद्यूषिष्टाम्, अदुद्यूषिषुः, अदुद्यूषीः, अदुद्यूषिष्टम्, अदुद्यूषिष्ट, अदुद्यूषिषम्, अदुद्यूषिष्व, अदुद्यूषिष्म। लृङि अदुद्यूषिष्यत्, अदुद्यूषिष्यताम्, अदुद्यूषिष्यन्, अदुद्यूषिष्यः, अदुद्यूषिष्यतम्, अदुद्यूषिष्यत, अदुद्यूषिष्यम्, अदुद्यूषिष्याव, अदुद्यूषिष्याम इति इमानि रूपाणि भवन्ति। समीचीनम्। इदानीं इट् पक्षे, नाम प्रकृतसूत्रेणैव यस्मिन् पक्षे इडागमः भवति तत्र कथ्यते। इट् पक्षयाः दिदे विशति व्याख्याता कथयति अझलादित्वात् सनः अझलादित्वान्न सनः कित्वम्। अतो नोट् तस्य निमित्तानि अपि अपगच्छन्ति, किन्तु लघुपदगुण इति भावः। समीचीनं। दिदे विशति इत्यादीनि रूपाणि वयं पूर्वम् उक्त्वा आगताः स्मः गतसूत्रस्य प्रत्युदाहरणे, अतः पुनः वक्तव्यस्य अपेक्षा नास्ति। अग्रे तत्र कः विशेषः उच्यमानः अस्ति इति पश्यामः। व्याख्याता कथयति इवन्तस्योदाहरणान्तरं स्यु धातोः सुस्यूषति इति वक्ष्यते। नाम इदम् उदाहरणम् अग्रे अचिरेण अत्रैव अस्मिन्नेव प्रकरणे वक्ष्यते। सम्यक् कथयति तत्र द्वितीयस्य षत्वम् आशङ्क्याः स्तौतिण्योरिति
सम्यक्। इदानीम् अस्तु, अग्रिमविचारे प्रवेशनात् पूर्वं स्तौत्रिण्योरेव षण्यभ्यासात् इति एतद् यत् सूत्रं वर्तते तत्र आम् प्रकृतसूत्रम् अग्रे पठिष्यते इति भाति। अभ्यासेन इणः परस्य स्तौत्रिण्योरेव सस्य शः स्यात् शभूते सनि नान्यस्य तुष्टूषति। एवम् एवम् एवं 27 नाम तत्र कौमुदीसङ्ख्यां पश्यामः चेत् 27 इति सङ्ख्या भवति। अस्मिन्नेव प्रकरणे तत्र अग्रे पठिष्यते। भवतां सविधे तत्र मोतिलाल् बनारसीदास् इति पुस्तकमस्ति चेत् 64-चतुश्शततमे पृष्ठे सूत्रमस्ति। स्तौत्रिण्योरेव षण्यभ्यासात् अभ्यास इणः परस्य स्तौत्रिण्योः एव सस्य शः स्यात् शभूते सनि नान्यस्य इति तस्य सूत्र तत्र तुष्टूषति इति उदाहरणं दीयते। तस्य किञ्चित् अर्थः अत्र अस्माकं यदि बुद्धौ अस्ति तर्हि अत्रत्यस्य विचारस्य स्पष्टता भवति। एवं खलु? अस्तु, तस्य सूत्रार्थः सामान्येन दृष्टः। अतः अत्र किं कथयति, पुनः पश्यामः। इवन्तस्योदाहरणान्तरं सिबुधातोः सुस्यूषति इति वक्ष्यते। तत्र द्वितीयस्य नाम अभ्यासात् द्वितीयखण्डः यः तस्य षत्वम् आशङ्क्याः स्तौत्रिण्योरिति मूले पश्यन्तु किमुक्तवान्। स्तौत्रिण्योरेव इति वक्ष्यमाण नियमान्नशः इत्यस्ति। तत्र न अत्र वस्तुतः द्वितीयस्य षत्वं यदस्ति तत् केन प्राप्तम् इति चेत् स्थादिष्वभ्यासेन चाभ्यासस्य इत्यनेन। तद् वक्ष्यमाणनियमकारणात् अत्र न प्रवर्तते। वक्ष्यमाणनियमः कः इति चेत् तदेव तस्य सामान्येन सूत्रार्थः ज्ञेयः एव भवति। किं स्तौतीण्यन्तयोः एव सस्य शः स्यात् शभूते सनि नान्यस्य इत्युच्यते। सम्यक्। नाम तत्र परिगणनसामर्थ्यात् अन्ये शां शभूते सनि परतः षत्वं वारितं भवति इति भावः। कथयति सुस्यूषति कथयति स्यूधातोः सनि इडभावे दुद्यूषतीवद्रूपम् इडपक्षे आह सिसे विशति इति। नाम सर्वापि प्रक्रिया गतधातुवदेव अस्ति। स्यु इति अस्ति। सर्वम् ऊठादिकं सर्वं तत्पूर्ववदेव भवति। अतः अत्र सुस्यूषा इति इडभावपक्षे रूपाणि आदौ वदामः। तत्र सुस्यूषति, सुस्यूषतः, सुस्यूषन्ति, सुस्यूषसि, सुस्यूषथः, सुस्यूषथ, सुस्यूषामि, सुस्यूषावः, सुस्यूषामः। लिटि सुस्यूषाञ्चकार, सुस्यूषाञ्चक्रतुः, सुस्यूषाञ्चक्रुः। एवं मध्यमपुरुषे सुस्यूषाञ्चकरथ, सुस्यूषाञ्चक्रतुः, सुस्यूषाञ्चक्र, सुस्यूषाञ्चकरथ, सुस्यूषाञ्चकर, सुस्यूषाञ्चक्रुव, सुस्यूषाञ्चक्रिम। भुविलिटि सुस्यूषां बभूव, सुस्यूषां बभूवतुः, सुस्यूषां बभूवुः, सुस्यूषां बभूविथ, सुस्यूषां बभूवथुः, सुस्यूषां बभूव, सुस्यूषां बभूव, सुस्यूषां बभूविव, सुस्यूषां बभूविम। असिलिटि सुस्यूषामास, सुस्यूषामासतुः, सुस्यूषामासुः, सुस्यूषामासिथ, सुस्यूषामासथुः, सुस्यूषामास, स सुस्यूषामासिव, सुस्यूषामासिम। लुटि सुस्यूषिता, सुस्यूषितारु, सुस्यूषितारः, सुस्यूषितासि, सुस्यूषितास्तः, सुस्यूषितास्थ, सुस्यूषितास्मि, सुस्यूषितास्वः, सुस्यूषितास्मः। लुटि सुस्यूषिष्यति, सुस्यूषिष्यतः, सुस्यूषिष्यन्ति, सुस्यूषिष्यसि, सुस्यूषिष्यथः, सुस्यूषिष्यथ, सुस्यूषिष्यामि, सुस्यूषिष्यावः, सुस्यूषिष्यामः। लोटि सुस्यूषतु, सुस्यूषतात्, सुस्यूषतं, सुस्यूषत, सुस्यूषाणि, सुस्यूषाव, सुस्यूषामः। लङि
असुस्यूषत् असुस्यूषताम् असुस्यूषन् असुस्यूषः असुस्यूषतम् असुस्यूषत असुस्यूषम् असुस्यूषाव असुस्यूषाम विधिनी सुस्यूषेत् सुस्यूषेतां सुस्यूषेयुः सुस्यूषेः सुस्यूषेतं सुस्यूषेत सुस्यूषेयं सुस्यूषेव सुस्यूषेम आशीलिङ्गि सुस्यूष्यात् सुस्यूष्यात् सुस्यूष्यास्तां सुस्यूष्यास्ता सुस्यूष्यासुः सुस्यूष्याः सुस्यूष्यास्तं सुस्यूष्यास्ता सुस्यूष्यासं सुस्यूष्यास्व सुस्यूष्यास्म लुङि असुस्यूषीत् असुस्यूशिष्टाम् असुस्यूशिषुः असुस्यूषीः असुस्यूशिष्टम् असुस्यूशिष्ट असुस्यूशिषम् असुस्यूशिष्व असुस्यूशिष्म लृङि असुस्यूशिष्यत् असुस्यूशिष्यताम् असुस्यूशिष्यन् असुस्यूशिष्यः असुस्यूशिष्यतम् असुस्यूशिष्यत असुस्यूशिष्यम् असुस्यूशिष्याव असुस्यूशिष्याम इति इमानि अत्र रूपाणि भवन्ति। ततः सनः इटः पक्षे तत्र ऊढ इत्यादिकं न भवति, निमित्ताभावे सति लघुपदगुणः भवति। अतः सिसे विष इति तत्र धातुः सम्पद्यते अस्य लटि सिसे विशति सिसे विशतः सिसे विशन्ति सिसे विशसि सिसे विशथः सिसे विशथ सिसे विशामि सिसे विशावः सिसे विशामः एवं खलु। ततः लिटि सिसे विषाञ्चकार सिसे विषाञ्चक्रतुः सिसे विषाञ्चक्रुः सिसे विषाञ्चक्रथ सिसे विषाञ्चक्रथुः सिसे विषाञ्चक्र सिसे विषाञ्चकार सिसे विषाञ्चकर सिसे विषाञ्चक्रुव सिसे विषाञ्चक्रुम भुविलिटि सिसे विषां बभूव सिसे विषां बभूवतुः सिसे विषां बभूवुः सिसे विषां बभूविथ सिसे विषां बभूवथुः सिसे विषां बभूव सिसे विषां बभूव सिसे विषां बभूविव सिसे विषां बभूविम असिलिटि सिसे विषामास सिसे विषामासतुः सिसे विषामासुः सिसे विषामासिथ सिसे विषामासथुः सिसे विषामास सिसे विषामास सिसे विषामासिव सिसे विषामासिम लुटि सिसे विषिता सिसे विषितारु सिसे विषितारः सिसे विषितासि सिसे विषितास्थः सिसे विषितास्थ सिसे विषितास्मि सिसे विषितास्वः सिसे विषितास्मः लृटि सिसे विशिष्यति सिसे विशिष्यतः सिसे विशिष्यन्ति सिसे विशिष्यसि सिसे विशिष्यथः सिसे विशिष्यथ सिसे विशिष्यामि सिसे विशिष्यावः सिसे विशिष्यामः लोटि सिसे विशतु सिसे विशतात् सिसे विशतां सिसे विशन्तु सिसे विश सिसे विशतात् सिसे विशतं सिसे विशत सिसे विषाणि सिसे विषाव सिसे विषाम लङि असिसे विशत् असिसे विशताम् असिसे विशन् असिसे विषः असिसे विशतम् असिसे विशत असिसे विषम् असिसे विषाव असिसे विषाम विधिलिङ् सिसे विषयत् सिसे विषयतां सिसे विषययुः सिसे विषयः सिसे विषयतं सिसे विषयता सिसे विषयं सिसे विषयव सिसे विषयम आशीलिङ्गि सिसे विषयात् सिसे विषयास्तां सिसे विषयासुः सिसे विषयाः सिसे विषयास्तं सिसे विषयास्ता सिसे विषयासं सिसे विषयास्व सिसे विषयास्म लुङि असिसे विषीत् असिसे विशिष्टाम् असिसे विशिशुः असिसे विषीः असिसे विष्टम् असिसे विष्टा असिसे विषम् असिसे विषाव असिसे विषम नैव मध्यमपुरुषे पुनः वदामि असिसे विषीः असिसे विशिष्टम् असिसे विशिष्ट असिसे विशिषम् असिसे विशिष्व असिसे विशिष्म एवं स्युः किल। अस्तु अग्रे लृङि असिसे विशिष्यत् असिसे विशिष्यताम् असिसे विशिष्यन् असिसे विशिष्यः असिसे विशिष्यतम् असिसे विशिष्यत असिसे विशिष्यम् असिसे विशिष्याव असिसे विशिष्याम इति इमानि अत्र रूपाणि भवन्ति इति इवन्तस्य तत्र धातुद्वयमादाय उदाहृतम् अत्र
इदानीम् अग्रिमः विषयः सूत्रे भवति ऋद् धातोः सन्दर्भे अग्रे विशेषः द्रष्टव्यः भविष्यति। तत् सम्बद्धं सूत्रम् अग्रे पठनीयम् अस्ति। अपि च क्रमशः अस्मिन् सूत्रे सनिवन्त इत्यादिसूत्रे परिगणितानां धातूनां विषये अपि वयं विशेषम् अग्रे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते सन् प्रकरणस्यास्य सप्तमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।